वसुदेवसुतं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परब्रह्मा तस्मै श्री गुरुवे नमः तस्मै श्री गुरुवे नमः हरि ओम श्री परमात्मने नमः अथ पंचदशोऽध्यायः श्री भगवान् यस्तौ वेद स वेदवित् अधश्चोद्वप्लसुतस्य शाखा गुणप्रस्य पुनः लोके न रूपमस्य तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अस्वस्थमेनौ सुविडूढमूल मसङ्गशस्त्रेण न दरेण छित्त्वा ततः पदं तत्परिमार्गितव्यै यस्मिन् गता न निवर्तन्ति भूय तमेव चाद्वं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसुता पुराणी निर्मोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसञ्ज्ञै गच्छन्तमूढा पदमव्ययं तत् न तद्भासयति सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशु जीवलोके जीवभूता सनातना मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थान कर्षति शरीरं यद्वाप्नोति यच्चाप्युग्रमतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनस्ताय विषयानुपसेवते उत्क्रामन्तः स्थितौ वापि भुञ्जानौ वा गुणावितं पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदा ते जगतं तेजो जगत् भासयतेऽखिलं यच्चन्द्रमसि यच्च गगनं तत्तेजो विरिमामकम् गामांश्च च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधः सर्वास्मुतव रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाशिकः प्राणपानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहौ हृदि सन्ति विच्छु
सुतीर्थानमपोव्ययञ्च वेदैश्च सर्वैरहमेव विद्यो वेदाञ्च कृत् वेदविदेव चाहम् द्वामिमौ पुरुषौ लोके च साक्षरैव च क्षरः सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदतः यो लोकत्रयमविश्य बिभर्त्यव्यईश्वरः यस्मात् यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमम् स सर्वं भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः हरि ओम्। श्री